हरि ओम्। ओम श्री गुरुभ्यो नमः। सर्वेभ्यः सर्वेषां हार्दं स्वागतम्। आदौ प्रार्थनं कुर्मः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती, प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकाम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। नमोऽस्तु ते व्यासविशालबुद्धे, फुल्लारविन्दायतपत्रनेत्रा, येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। धन्यवादः। नमस्सर्वेभ्यः। अद्य गतकक्षायां वयं श्लोकद्वयं पठितवन्तः। अद्य एतद् प्रथमश्लोकमस्ति, भगवद्गीतायाः विषयं वर्तते एतत् प्रथमश्लोकं। द्वितीयश्लोकं द्वितीयश्लोकमस्ति, व्यासमहर्षेः स्तुतिम् अस्ति। इदानीम् अद्य तृतीयश्लोकम्, एतद् कृष्णस्तुतिः अस्ति, कृष्णस्य स्तुतिः अहं पाठयामि, भवन्तः अनुवर्तयन्तु। अस्तु। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। अत्र प्रपन्नपारिजाताय, प्रपन्नानां पारिजातः इति अत्र वक्तुं शक्यते। अत्र एतद् वृक्षस्य विशेषम् अस्ति। अत्र प्रपन्नः इत्युक्ते शरणागतं यः शरणागतः अस्ति सः, एतत् पारिजातवृक्षस्य विशेषणम् अस्ति। अत्र समुद्रमथने यः पारिजातः वृक्षः जातः अस्ति किल, तदेव वृक्षः इति वृक्षस्य विशेषणं पारिजाताय प्रपन्न। अत्र तोत्रवेत्रैकपाणये, अत्र तोत्र इत्युक्ते काष्ठः, स्टिक् इति वदामः खलु, तद्। वेत्र इत्युक्ते वेणु यत्र तत्र काष्ठेन रचितमस्ति किल वेणु, तदेव अस्ति तोत्रवेत्रै कपाणय। वेत्रक पाणे इत्युक्ते अस्माकं हस्त इति वक्तुं शक्यते, तदेव। अत्र स्तोत्रम् एकं पाणौ यस्य सः, अत्र पाणं यः वेत्रम् अस्ति तदेव स्तोत्रवेत्रैकपाणौ इति। अनन्तरं ज्ञानमुद्रा यस्य सः, या मुद्रा ज्ञानमुद्रं या धरति सः एव, सः कृष्णः खलु। ज्ञानमुद्र एकहस्ते ज्ञानमुद्रः अस्ति, सः कृष्णः इति। गीतामृत दुहे नमः। गीतामृतदुः इति शब्दमस्ति। अत्र गीतामृतस्य दोहनं करोति यः सः इति। गीतामृतदुहि यः भवति सः एव, गीता एव अमृतं, गीतामृतं दोग्धि तस्य इति तस्य इति अस्ति।
अत्र सर्वस्य विवरणम् एवम् अस्ति। कीदृशः कृष्णः अस्ति, अत्र कृष्णस्य विशेषणम् अस्ति। अत्र कीदृशः कृष्णः अस्ति, सः प्रपन्नानां पारिजातः अस्ति। पुनः गीतामृतस्य दोग्धः अस्ति कृष्णः। पुनः तस्य एकस्मिन् हस्ते तोत्रवेत्रम् अस्ति, अपरस्मिन् हस्ते ज्ञानामुद्रः मुद्रा अपि अस्ति इति। सः प्रपन्नपारिजातः अर्जुनः कृष्णं प्रपन्नवान्, अतः तस्य कृते गीतामृतं यच्छति कृष्णः इति अर्थम् अस्ति। अन्यदपि यः शरणागतः अस्ति, अयं श्लोकः कृष्णं प्रार्थयन् गीतामाहात्म्यम् अपि वदति। प्रपन्नः सः यः सम्पूर्णतया ईश्वरं समर्पयति, तादृशस्य हि देवः कृष्णः। सर्वदा वृक्षः इव भगवन्तः पश्चात् गीतायां वदति, अत्र चिन्तनं विना अन्य भक्तां मा सेवमानानाम् इति, जनाय हितं सर्वम् एव करोति इति अत्र अस्ति। अत्र बहु सुलभम् अस्ति श्लोकः वक्तुं। पठन्तु, अहं वदामि। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सुजाता KR भगिनी। प्रपन्नपारिजाताय सुजाता KR भगिनी। शेखर। Ma'am, I am here, ma'am. Okay. प्रपन्नपारिजाताय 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 वेत्रैः स्तोत्रवेत्रैः कपाणये कपाणये ज्ञानमुद्राय ज्ञानमुद्राय कृष्णाय कृष्णाय गीतामृतदुहे नमः। गीतामृतदुहे नमः। गीतामृतदुहे नमः। प्रपन्नपारिजाताय प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये अत्र स्तोत्रवेत्रैकपाणये द्र नास्ति भगिनि, वेत्र त्र टियर् वेत्र वेत्रै वेत्रै हा स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। गीतामृतदुहे नमः। गीतामृतदुहे एवं न, नमः। गीतामृत स्प्लिट् अत्र श्लोकमध्ये पूर्वे एव उक्तवती किल, इदानीं गीतामृत इति वक्तव्यम्। गीतामृतदुहे नमः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः।
प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. सम्यक्. अन्य शेखर महोदय. आं भगिनि. अस्तु भगिनि. वदतु. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. सम्यक्. भुवना बालाजी भगिनी. सरसिजा भगिनी. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये वैत्र नास्ति भगिनि, वेत्र वे स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. ललिता सत्यनारायणन भगिनी. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये भगिनि, वे ओन्ली. स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. आर्या महेंद्र. The other person, can you mute yourself, please? Only Arya Mahendra will chant. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. Once again. महोदय एकवारं वदतु. Arya, you can chant once again. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. सम्यक्. Vijaya Subramanian. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. एकवारं. Once again भगिनि. Vijaya Subramanian भगिनी.
You can chant once again. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. नेक्स्ट श्लोकम् अत्र वसुदेवसुतन् इति अस्ति. अत्र अनुस्वारानन्तरं दकार अस्ति. दकार तवर्गस्य वर्णः अस्ति. अत्र तवर्गस्य अन्तिमवर्णः ता ता दा दा न इति भविष्यति खलु अत्र. सो अत्र अनुस्वार अनन्तरं दकार अस्ति चेत् अत्र नकार वक्तव्यम्, अनुनासिकवर्णं वक्तव्यम् अत्र. अतः वसुदेवसुतन् देवम् इति वक्तव्यम्. अत्रापि वक्तुं शक्यते. अत्र स्थगयति खलु वयम्, अतः एव देवम् एव वक्तव्यं. नो चेत् सम्पूर्णवाक्यं वदति चेत् देवं कंसम् एतद् आगच्छति. अत्र ककार अनुस्वारानन्तरं ककार अस्ति. ककारस्य पञ्चमवर्णः अस्ति ञकार. क क ग ग ञ अस्ति किल, तदत्र वक्तव्यम्. अनुस्वारानन्तर ककार अस्ति चेत् ककारस्य पञ्चमवर्णम्, अनुस्वारानन्तर दकार अस्ति चेत् तकार दा इति तकारस्य वर्णः खलु, अतः तकारस्य पञ्चमवर्णं वक्तव्यम्. अत्रापि कृष्णं वन्दे अस्ति. कृष्णं वन्दे इति वदति चेत् सम्यक् अस्ति, परन्तु अत्र अनुस्वार रूल्स् अस्ति किल, अतः एव पूर्वे उक्तवन्तः किल वयं तदेव अत्र कुर्मः इति. अत्रापि नन्दम् अस्ति किल, नन्दम् अत्र स्थगयति वयम्, अतः नन्दं मकार एव वक्तव्यं. न स्थगयति चेत् कण्टिन्यूस् वदति चेत् नन्दं कृष्ण इति आगच्छति. किमर्थम् इत्युक्ते अत्र ककार अस्ति. ककारस्य पञ्चमवर्ण किम् अस्ति, ञकार खलु, अतः अत्र नन्दं कृष्ण इति आगच्छति. अनन्तरम् अत्र वकार अनुस्वारानन्तर वकार अस्ति, अतः कृष्णौ वन्दे इति वक्तव्यं. वकारस्य परसवर्ण वा अस्ति, अतः कृष्ण एतद् परसवर्ण इति वदति. सो वकारस्य या वा ल त्रयः अस्ति किल, त्रयस्य परसवर्ण अनुनासिक या वा ल तदेव अत्र भविष्यति. किं या इति अनुनासिक, एतद् अनुनासिक इति वदति. यकारस्य वकारस्य वा अस्ति किल, तदपि एतदपि अनुनासिक. या वा ला तदेव अस्ति, लकारस्य ला एव अनुनासिकवर्णम् अस्ति, अतः तदेव तदेव अत्र वक्तव्यम् इति. अस्तु, इदानीम् अवगतं खलु. न अवगच्छति चेत् अत्र पठनसमये वदामि. वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं. वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्. अत्र अनुराधा सम्पत् भगिनी. देवम् अत्र अनुराधा अहं सम्पत् वन्दे. अहं किं वन्दे भगिनी, एकनिमिषं भगिनी. एकनिमिषं तिष्ठतु. अहं कम् अथवा किं वन्दे इत्युक्ते अत्र अहं कृष्णं नमामि. वसुदेवसुतम्, अत्र वसुदेवसुत वसुदेव अस्ति किल, तस्य सुत देवम्, अत्र कृष्ण अस्ति. कृष्ण वसुदेवसुतः कृष्ण. कं वन्दे इत्युक्ते अहं कृष्णं नमामि इति अर्थः अत्र अस्ति. कृष्णशब्दस्य अत्र सर्वाणि विशेषणानि अत्र भवन्ति. अत्र अन्यानि विशेषणानि वसुदेवसुतम् अस्ति, कंसचाणूरः अपि अस्ति, अत्र चाणूरमर्दनम् अस्ति, देवकी परमानन्दम् अस्ति, अनन्तरं जगद्गुरुम्. अत्र एतानि सर्वाणि अपि कृष्णम् इति
इत्यस्य विशेषणं भवन्ति अत्र वसुदेवस्य सुतः तम् अत्र वसोः सुतः श्रीकृष्णः वसुदेवः अस्ति किल वसुदेव कृष्णस्य पितः वसुदेव तस्य सुतः श्रीकृष्णः इति देवम् अत्र भगवन्तम् इति अर्थः कंसचाणूर अत्र मर्दनं कृतवन्तः किल कंसचाणूर इति राक्षसान् कृष्णः मर्दनं कृतवन्तः किल तदेव अत्र देवकी परमानन्दं देवकी अत्र देवक्याः आनन्दं यः करोति देवक्याः परमानन्दं यः अस्ति सः इति कृष्णः खलु जगद्गुरुः जगतः गुरुः इति कृष्णः एव इति अत्र अस्ति अस्तु वसुदेवसुतं देवं कंसचाणूर मर्दनं देवकी अत्र दीर्घमस्ति देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं सम्यक् दीपिका भगिनी हाँ भगिनी I should tell वसुदेवसुतं देवं कंसचारूणमर्दनं चाणूर कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्
Once again, I should tell Bhagini. ಹ್ಮ್ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् अत्र कृष्णौ वकार अस्ति किल तद् कृष्ण वक्तव्यम् कृष्णौ वन्दे जगद्गुरुम् सम्यक् Thank you. ಮಂಜುಳಾ ಭಗಿನಿ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् ಪದ್ಮಶ್ರೀ ಭಗಿನಿ नमस्ते जी। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ट्यून् भिन्नम् अस्ति अनन्तरम् एतद् ट्यून् पाठयतु पठतु ನೈನಾ ಭಗಿನಿ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् वसुदेवसुतं देवं भगिनि कंस नास्ति कम् कंस कन् नास्ति नकार कथम् आगच्छति किमर्थम् आगच्छति अत्र सकारस्य परसवर्ण नकार नास्ति खलु तदेव कम् एव वक्तव्यम् अत्र कन् नास्ति कम् मकार पापा बाबा मा अस्ति किल मा कंस कंस नास्ति कंस संस्कृतमध्ये कंस इति न वक्तव्यं कंस इति एव कंसचाणूरमर्दनं देवकी स्टार्टिंग वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे कृष्णौ वन्दे जगद्गुरुम् सौम्या भगिनी वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् नेक्स्ट श्लोकं कुर्मः भीष्मद्रोणतटा जयद्रथजना गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी
सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। अत्र विसर्गानन्तरं ककार विसर्गानन्तरं ककार अस्ति। अत्र एतद् जिह्वामूलीया इति कथ्यते। विसर्गानन्तरं क ख आगच्छति चेत् एतद् जिह्वामूलीया। अत्र किं वक्तव्यम् इत्युक्ते कः हाफ् ह हेच् ह वक्तव्यं। कः केशवः गच्छतकालेन तद् वयं जानीमः। इदानीं वदामि। अत्र पूर्वतनश्लोके वयं कृष्णस्य स्तुतिं दृष्टवन्तः। इदानीम् अस्मिन् श्लोके सम्पूर्ण कुरुक्षेत्रयुद्धस्य वर्णनं अत्र तत्र वर्त्यते, अत्र अस्ति। वर्णनं करोति। अत्र कुरुक्षेत्रयुद्धं यत्र उपमेयं भवति तत्र नदी, एतत् उपमानं नदी इति अत्र अस्ति। नदीरूपेण युद्धं वर्ण्यते इति अत्र विशेषम् अस्ति। इदानीम् अत्र रणनदी अस्ति किल, सा रणनदी इति। सा रणनदी सोत्तीर्णा। अत्र रणनदी इत्युक्ते पाण्डवैः उत्तीर्णः खलु इति अन्वयम् अत्र वर्तते। कैवर्तकः इत्युक्ते नौकायाः चालकः। कैवर्तक अत्र अस्ति किल, तद् नौकायाः चालक इति अर्थम् अस्ति। नौकायाः चालकः कः अस्ति? केशवः अस्ति। केशव इत्युक्ते कृष्णः खलु कैवर्तकः। कैवर्तकः खलु, अतः सा रणनदी पाण्डवैः उत्तीर्णः इति। रणनद्याः विशेषणानि अत्र बहूनि सन्ति। अत्र किं किम् अस्ति इत्युक्ते भीष्मद्रोणतटा, अनन्तरं जयद्रथजला, पुनः गान्धारनीलोत्पला, अनन्तरं शल्यग्राहवती कृपेण, शल्यग्राहवती वाहिनी, वेलाकुला, अश्वत्थाम, विकर्ण, घोरमकर, अनन्तरं दुर्योधनावर्तिनी इति अस्ति। इदानीम् अत्र सर्वाणि, एतत् सर्वाणि अस्ति किल, सर्वम् अपि रणनदी इत्यस्य विशेषणम् अस्ति। अत्र वयं क्रमशः गच्छामः। अत्र भीष्मद्रोणौ, अत्र भीष्मद्रोणतटा अस्ति किल, अत्र भीष्मद्रोणौ, अत्र अधिकतटौ, अत्र भीष्मद्रोणतटा इति वक्तुं शक्यते। अत्र नद्याः विशेषणम् अत्र अस्ति। अत्र नदी अत्र स्त्रीलिङ्ग अस्ति किल, अतः तटा अत्र स्त्रीलिङ्गम् अत्र भवति। गान्धारनीलोत्पलं, गान्धारनीलोत्पलम् अत्र यस्य सः अस्ति। गान्धार नाम, गान्धार इत्युक्ते शकुनि। शकुनि अत्र नीलोत्पलरूपेण अस्यां नद्याम् अस्ति इति अर्थः अत्र अस्ति। नीलं च उत्पलं च इति वक्तुं शक्यते। कृपया एतद् मा करोतु, लैन् मा करोतु कृपया, रूपा भगिनी। अनन्तरं नीलम् इत्युक्ते जानाति किल, नीलवर्णः। अत्र उत्पल, नीलोत्पल, नील उत्पल इत्युक्ते कृष्णवर्णस्य शिला इति अत्र वक्तुं शक्यते, उपला। नीलोत्पल अत्र किञ्चित् तकारस्य रहितं वक्तव्यम् अस्ति। अत्र अपि अर्धम् एव वक्तव्यम् इति। नीलोत्पलम् अत्र बहिः आकर्षणम् अस्ति, नालारूपेण जलम् अन्तः अस्ति इति, बहु सुन्दरम् अस्ति तद् अस्ति पुष्पः इति अत्र वक्तुं शक्यते। नीलोत्पला इति शिलस्य वर्णनम् अस्ति। अनन्तरं शल्यग्राहवती, अत्र विवरणं। ग्राहः इत्युक्ते मकरः, मकरः जानाति खलु, सः एव मकरः। शल्यः एव ग्राहः इति। अत्र शल्यः ग्राहः इति उक्तः अस्ति। अनन्तरं कृपेण वहनी, वहन् इति शब्दस्य स्त्रीलिङ्गं वहनी इति भवति, अतः वहनी इति अर्थम् अत्र। वहन् नाम वहन इत्युक्ते वहनी। अत्र प्रवाहः अथवा प्रवाहः इति वक्तुं शक्यते। तद् सः जलप्रवाहः वहनी इति उच्यते। अत्र
वाहनस्य कारणं येन कृपेण भवति इति कारणं कृपेण भवति इति अत्र कृपा इत्युक्ते कृपाचार्येण भवति इति अश्वत्थाम विकर्ण घोरमकरौ यस्य सः इति विशेषणम् अत्र अस्ति दुर्योधनः एव आवर्तिनी अत्र दुर्योधनः अस्ति किल सः एव आवर्तिनी अस्ति इति वेला वेला इत्युक्ते तरङ्गः अत्र समुद्रस्य तरङ्गः भवति किल नद्याः तरङ्गः भवति किल उर्वी उर्वी इति अनन्तरं बहवः शब्दाः वक्तुं शक्यते अत्र तरङ्गः सः वेलाकुला इति वक्तुम् आकुला वेलाकुला इति वेलः कर्णेन भवति इति अत्र कथम् अभवत् इति नदी कर्णः अपि तरङ्गः रूपेण कार्यं करोति इति अत्र अर्थः अस्ति अत्र किम् अस्ति भीष्मद्रोण द्वयोः तटः मध्ये स्थितः जलः जयद्रथः इति गान्धारराज्य राजा अपि मध्य अत्र अत्र शिलाः इव स्थितवान् अस्ति शल्यः मकरः कृष्णः एव अत्र प्रवाहः कर्ण अपि भयानक किं तरङ्गः इति अश्वत्थाम विकर्णौ मकरः सदृशः दुर्योधन अत्र अपि किं वदति आवर्तिनी अत्र किं वदति नद्याः मध्य कन्नडभाषां सुळि इति वदति तदेव दुर्योधनः इति अस्ति अत्र एतद् रणनदी पाण्डवाः तारितवन्तः तस्य अम्बिगः किं वदति सः एव कृष्णः केशवः इति अत्र विवरणम् अस्ति इदानीं भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः सेजल वकार्या भगिनी भीष्मद्रोणतटा जयद्रथजला अहं वदामि भवती अनुवर्तयतु अस्तु वा दीदी I can understand English Hindi Bhagini, just wait. Teacher will recite. Then after her, you repeat. भीष्मद्रोणतटा भगिनी श्रीदेवी भगिनी श्रीदेवी एम मेहता भगिनी भीष्मद्रोणतटा एकवारं भीष्मद्रोणतटा जयद्रथजला जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती अत्र द्वित्वमस्ति शल्यग्रा इति वक्तव्यं शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम
विकर्ण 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 घोरमकरा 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 दुर्योधना वर्तिनी दुर्योधनावर्तिनी दुर्योधनावर्तिनी सोत्तीर्णा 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 खलु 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 पाण्डवैः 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 रणनदी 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 कैवर्तकः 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 केशवः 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 भीष्मद्रोणतटा जयद्रथजला भीष्मद्रोणतटा जयद्रथजला अत्र महाप्राणमस्ति जयद्रथजला जयद्रथजला once again भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला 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 शल्यग्राहवती अत्रापि द्वित्वमस्ति शल्यग्राहवती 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 कृपेण वहनी कृपेण वहनी कृपेण वहनी कर्णेन वेलाकुला कर्णेन वेलाकुला कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा अश्वत्थामविकर्ण घोरमकरा अश्वत्थामविकर्ण घोरमकरा दुर्योधनावर्तिनी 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 सोत्तीर्णा खलु सोत्तीर्णा खलु सोत्तीर्णा खलु पाण्डवैरणनदी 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 कैवर्तकः केशवः कैवर्तकः केशवः कः न वक्तव्यं कः हाफ् का कैवर्तकः हाफ् हेच् वक्तव्यं हा कैवर्तक केशवः कः हा कः हा हा कैवर्तकः केशवः अनन्तरम् आगच्छति कैवर्तकः केशवः का न भगिनि कः सम्पूर्णविसर्ग न वक्तव्यं कः हाफ् हा हकार वक्तव्यम् ओके न प्राक्टिस् करोतु आगच्छति चिन्ता नास्ति कैवर्तकः केशवः कैवर्तक केशवः भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला भीष्मद्रोणतटा जयद्रथजला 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 भीष्मद्रोणतटा जयद्रथजला जयद्रथजला द्वित्वं जयद्रथजला जयद्रथजला भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला शल्यग्राहवती
शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोर मकर दुर्योधनावर्तिनी अश्वत्थाम विकर्ण घोरमकर दुर्योधनावर्तिनी अश्वत्थाम विकर्ण घोरमकर दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः सोत्तीर्ण खलु पाण्डवैः सोत्तीर्णा अत्र दीर्घमस्ति ती दीर्घमस्ति नापि दीर्घं सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः सोत्तीर्णा खलु पाण्डवैः रणनदी वैः न भगिनि वै न पाण्डवैरणनदी पठतु सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः कः केशवः सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः फुल् श्लोक पठतु भीष्मद्रोणतट भीष्मद्रोणतट जयद्रथ जला गांधार नीलोत्पला शल्यग्राहवती शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः भीष्मद्रोणतटा जयद्रथ जला गांधार नीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः सम्यक् प्राक्टिस् करोतु आगच्छति देविका राजसिंहं तैलं श्रीलक्ष्मी भगिनी भीष्मद्रोणतटा जयद्रथा जला भगिनी एकनिमिषं भगिनी भीष्मद्रोणतटा जयद्रथ जला एवं वदन् भीष्मद्रोणतटा जयद्रथा जला जयाद्रथा न भगिनी जयद्रथ जला जयद्रथ जला भीष्मद्रोणतटा जयद्रथ जला गांधार नीलोत्पला शल्यग्राहवती शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अत्र दीर्घ अस्ति किल वेलाकुला कर्णेन वेलाकुला
अश्वत्थाम विकर्णगो एतद् दा नास्ति भगिनि ता तकार था अश्वत्थाम नाम अस्ति किल अश्वत्थाम अश्वत्थाम विकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरनदी कैवर्तकः केशवः कः न कैवर्तकः केशवः जिह्वामूले इति उक्तवती किल पूर्वे कैवर्तकः कैवर्तकः केशवः गायत्री के उमा पाटिल उमा पाटिल भगिनी Yes, Bhagini. I am ready, madam. उमा पाटिल भगिनी, you can recite. Yes. Hari Om. पठतु भगिनि उमा पाटिल भगिनी, you can recite. भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः विसर्ग अस्ति सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः सम्यक् एकवारं भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी वर्णेन कर्णेन वर्णेन नास्ति कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः गायत्री के भगिनी भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः सम्पूर्णं वदामि अथ गीताध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय
स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। शान्तिमन्त्रं वदामि। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। काले वश्यतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। धन्यवाद।